श्रीनारायणस्तुतिः। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं। यं ब्रह्मा वरुणेन्द्ररुद्रमरुतः स्तुवन्ति दिव्यैस्तवैः वेदैः शाङ्कपदक्रमोपनिषदैर्गायन्ति यं सामगाः। ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यं योगिनो यस्यान्तं न विदुः सुरासुरगणा देवाय तस्मै नमः। हे राम पुरुषोत्तम नरहरे नारायण केशव गोविन्द गरुडध्वज गुणनिधे दामोदर माधव। हे कृष्ण कमलापते यदुपते सीतापते श्रीपते वैकुण्ठाधिपते चराचरपते लक्ष्मीपते पाहि माम्। आदौ रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेही हरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिर्दलनं समुद्रतरणं लङ्कापुरी दाहनं पश्चाद्रावणकुम्भकर्णहननम् एतद्धि रामायणम्। आदौ देवकी गर्भजननं गोपीगृहे वर्धनं मायापूतनजीवितापहरणं गोवर्धनोद्धारणं कंसोच्छेदनकौरवादिहननं कुन्तीसुतापालनम् एतत् श्रीमद्भागवतपुराणकथितं श्रीकृष्णलीलामृतं। कस्तूरीतिलकं ललाटपटले वक्षःस्थले कौस्तुभं नासाग्रे वरमौक्तिकं करतले वेणुः करे कङ्कणं सर्वाङ्गे हरिचन्दनं सुललितं कण्ठे च मुक्तावलिः। गोपश्री परिवेष्टितो विजयते गोपालचूडामणिः। फुल्लेन्दिवरकान्तिमिन्दुवदनं वरहावतंसप्रियं श्रीवत्साङ्गमुदारकौस्तुभधरं पीताम्बरं सुन्दरं गोपीनां नयनोत्पलार्चिततनुं गोगोपसङ्घावृतं गोविन्दं कणवेणुनादनपरं दिव्याङ्गभूषं भजे। सशङ्खचक्रं सकरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलकौस्तुभं श्रियं नमामि विष्णुं शिरसा चतुर्भुजं। त्वमेव माता च पिता त्वमेव त्वमेव बन्धुः सखा त्वमेव त्वमेव विद्या द्रविणं त्वमेव त्वमेव सर्वं मम देव देव। राम रामेति रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने। श्री विष्णु विजय स्तोत्रम्। देवा ऊचुः नतास्म विष्णुं जगदादिभूतं सुरासुरेन्द्रं जगदां प्रपालकं यन्नाभिपद्मात् किल पद्मयोनिर्बभूव तं वै शरणं गतास्मः। नमो नमो मत्स्यवपुर्धराय नमोऽस्तु ते कच्छपरूपधारणे नमः प्रकूर्मश्च नृसिंहरूपिणे तथा पुनर्वामनरूपिणे नमः। नमोऽस्तु ते शत्रुविनाशनाय रामाय रामाय दशास्यनाशिने प्रलम्बहन्त्रे सितवाससे नमो नमोऽस्तु बुद्धाय च दैत्यमोहिने म्लेच्छान्तकायापि च कल्किनाम्ने नमः पुनः क्रोडवपुर्धराय। जगद्धितार्थं च युगे युगे भवान् बिभर्ति रूपं त्वत्सुराभवाय निषूदितोऽयं ह्यधुना किल त्वया दैत्यो हिरण्याक्ष इति प्रगल्लभः। यश्चेन्द्रमुखान् किल लोकपालान् संहेलया चैव तिरश्चकार स वै त्वया देवहितार्थमेव निपातितो देवधर प्रसीद। त्वमस्य विश्वस्य विसर्गकर्ता ब्राह्मेण रूपेण च देवदेव पाता त्वमेवास्य युगे युगे च रूपाणि धत्से सुमनोहराणि। त्वमेव कालाग्निहरस्य भूत्वा विश्वं स्वयं नेष्यसि चान्तकाले अतो भवानेव च विश्वकारण। न ते परं जीवमजीवमीश यत्किञ्च भूतं च भविष्यरूपं प्रवर्तमानं च तथैव रूपं सर्वं त्वमेवासि चराचराख्यं न भाति विश्वं त्वदृतेन किञ्चित् अस्तीति नास्तीति च भेदनिष्ठं त्वय्येव भातं सदसत्स्वरूपं ततो भवन्तं कथमोऽपि देव न ज्ञातुर्महत्तव्यपक्वबुद्धिः ऋते भवत्पादपरायणं जनं तेनागता स्म शरणं शरण्यं। व्यास उवाच। ततो विष्णुः प्रसन्नात्मा उवाच त्रिदिवौकसः तुष्टोऽस्मि देवा भद्रं वो युष्मत्स्तोत्रेण साम्प्रतं य इदं पठेद्भक्त्या विजयस्तोत्रमादरात् न तस्य दुर्लभं देवास्त्रिषु लोकेषु किञ्चन। गवां शतसहस्रस्य सम्यग् दत्तस्य यत्फलं तत्फलं समवाप्नोति कीर्तनात् श्रवणान्नरः। सर्वकामप्रदं नित्यं देवदेवस्य कीर्तनम् अतः परं महाज्ञानं न भूतं न भविष्यति। श्री लक्ष्मी नारायण स्तोत्रम्। श्रीनिवास जगन्नाथ श्रीहरे भक्तवत्सल लक्ष्मीपते नमस्तुभ्यं त्राहि मां भवसागरात्। राधारमण गोविन्द भक्तकामप्रपूरक नारायण नमस्तुभ्यं त्राहि मां भवसागरात्। दामोदर महोदार सर्वापत्तिनिवारण हृषीकेश नमस्तुभ्यं त्राहि मां भवसागरात्। गरुडध्वज वैकुण्ठ निवासिन् केशवाच्युत जनार्दन नमस्तुभ्यं त्राहि मां भवसागरात्। शङ्खचक्रगदा पद्मधर श्रीवत्सलाञ्छन मेघश्याम नमस्तुभ्यं त्राहि मां भवसागरात्। त्वं माता त्वं पिता बन्धु सद्गुरुस्त्वं दयानिधिः त्वत्तोऽन्यो न परो देवस्त्राहि मां भवसागरात्। न जाने दानधर्मादि योगं यागं तपो जपं त्वं केवलं कुरु दयां त्राहि मां भवसागरात्। न मत्समो यद्यपि पापकर्ता न त्वत्समोऽथापि पापहर्ता विज्ञापितं त्वेतदशेषसाक्षिन् मामुद्धरार्थं पतितं तवाग्रे। श्रीनारायणस्तुतिः। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं। यं ब्रह्मा वरुणेन्द्ररुद्रमरुतः स्तुवन्ति दिव्यैस्तवैः वेदैः शाङ्कपदक्रमोपनिषदैर्गायन्ति यं सामगाः। ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यं योगिनो यस्यान्तं न विदुः सुरासुरगणा देवाय तस्मै नमः। हे राम पुरुषोत्तम नरहरे नारायण केशव गोविन्द गरुडध्वज गुणनिधे दामोदर माधव। हे कृष्ण कमलापते यदुपते सीतापते श्रीपते वैकुण्ठाधिपते चराचरपते लक्ष्मीपते पाहि माम्। आदौ रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिर्दलनं समुद्रतरणं लङ्कापुरी दाहनं पश्चाद्रावणकुम्भकर्णहननम् एतद्धि रामायणम्। आदौ देवकी गर्भजननं गोपीगृहे वर्धनं मायापूतनजीवितापहरणं गोवर्धनोद्धारणं कंसोच्छेदनकौरवादिहननं कुन्तीसुतापालनम् एतत् श्रीमद्भागवतपुराणकथितं श्रीकृष्णलीलामृतं। कस्तूरीतिलकं ललाटपटले वक्षःस्थले कौस्तुभं नासाग्रे वरमौक्तिकं करतले वेणुः करे कङ्कणं सर्वाङ्गे हरिचन्दनं सुललितं कण्ठे च मुक्तावलिः। गोपश्री परवेष्टितो विजयते गोपालचूडामणिः। फुल्लेन्दिवरकान्तिमिन्दुवदनं वरहावतंसप्रियं श्रीवत्साङ्गमुदारकौस्तुभधरं पीताम्बरं सुन्दरं गोपीनां नयनोत्पलार्चिततनुं गोगोपसङ्घावृतं गोविन्दं कणवेणुनादनपरं दिव्याङ्गभूषं भजे। सशङ्खचक्रं सकरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलकौस्तुभं श्रियं नमामि विष्णुं शिरसा चतुर्भुजम्। त्वमेव माता च पिता त्वमेव त्वमेव बन्धुः सखा त्वमेव त्वमेव विद्या द्रविणं त्वमेव त्वमेव सर्वं मम देव देव। राम रामेति रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने। श्री विष्णु विजय स्तोत्रम्। देवा ऊचुः नतास्म विष्णुं जगदादिभूतं सुरासुरेन्द्रं जगतां प्रपालकं यन्नाभिपद्मात् किल पद्मयोनिर्बभूव तं वै शरणं गता स्मः। नमो नमो मत्स्यवपुर्धराय नमोऽस्तु ते कच्छपरूपधारिणे नमः प्रकूर्मश्च नृसिंहरूपिणे तथा पुनर्वामनरूपिणे नमः। नमोऽस्तु ते शत्रुविनाशनाय रामाय रामाय दशास्यनाशिने प्रलम्बहन्त्रे सितवाससे नमो नमोऽस्तु बुद्धाय च दैत्यमोहिने म्लेच्छान्तकायापि च कल्किनाम्ने नमः पुनः क्रोडवपुर्धराय। जगद्धितार्थं च युगे युगे भवान् बिभर्ति रूपं त्वत्सुराभवाय निषूदितोऽयं ह्यधुना किल त्वया दैत्यो हिरण्याक्ष इति प्रगल्भः। यश्चेन्द्रमुखान् किल लोकपालान् संहेलया चैव तिरश्चकार स वै त्वया देवहितार्थमेव निपातितो देवधर प्रसीद। त्वमस्य विश्वस्य विसर्गकर्ता ब्राह्मेण रूपेण च देवदेव। पाता त्वमेवास्य युगे युगे च। रूपाणि धत्से सुमनोहराणि त्वमेव कालाग्निहरस्य भूत्वा विश्वं स्वयं नेष्यसि चान्तकाले। अतो भवान्नेव च विश्वकारण। न ते परं जीवमजीवमीश यत्किञ्च भूतं च भविष्यरूपं प्रवर्तमानं च तथैव रूपं सर्वं त्वमेवासि चराचराख्यं। न भाति विश्वं त्वदृतेन किञ्चित् अस्तीति नास्तीति च भेदनिष्ठं त्वय्येव भातं सदसत्स्वरूपं। ततो भवन्तं कथमोऽपि देव न ज्ञातुर्महत्तव्यपक्वबुद्धिः। ऋते भवत्पादपरायणं जनं तेनागता स्म शरणं शरण्यं। व्यास उवाच। ततो विष्णुः प्रसन्नात्मा उवाच त्रिदिवौकसः। तुष्टोऽस्मि देवा भद्रं वो युष्मत्स्तोत्रेण साम्प्रतं। य इदं पपठेद्भक्त्या विजयस्तोत्रमादरात् न तस्य दुर्लभं देवास्त्रिषु लोकेषु किञ्चन। गवां शतसहस्रस्य सम्यग् दत्तस्य यत्फलं तत्फलं समवाप्नोति कीर्तनात् श्रवणान्नरः। सर्वकामप्रदं नित्यं देवदेवस्य कीर्तनम्। अतः परं महाज्ञानं न भूतं न भविष्यति। श्रीलक्ष्मीनारायणस्तोत्रम्। श्रीनिवास जगन्नाथ श्रीहरे भक्तवत्सल लक्ष्मीपते नमस्तुभ्यं त्राहि मां भवसागरात्। राधारमण गोविन्द भक्तकामप्रपूरक नारायण नमस्तुभ्यं त्राहि मां भवसागरात्। दामोदर महोदार सर्वापत्तिनिवारण हृषीकेश नमस्तुभ्यं त्राहि मां भवसागरात्। गरुडध्वज वैकुण्ठ निवासिन् केशवाच्युत जनार्दन नमस्तुभ्यं त्राहि मां भवसागरात्। शङ्खचक्रगदा पद्मधर श्रीवत्सलाञ्छन मेघश्याम नमस्तुभ्यं त्राहि मां भवसागरात्। त्वं माता त्वं पिता बन्धु सद्गुरुस्त्वं दयानिधिः त्वत्तोऽन्यो न परो देवस्त्राहि मां भवसागरात्। न जाने दानधर्मादि योगं यागं तपो जपं त्वं केवलं कुरु दयां त्राहि मां भवसागरात्। न मत्समो यद्यपि पापकर्ता न त्वत्समोऽथापि पापहर्ता विज्ञापितं त्वेतदशेषसाक्षिन् मामुद्धरार्थं पतितं तवाग्रे। श्रीनारायणस्तुतिः। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं। यं ब्रह्मा वरुणेन्द्ररुद्रमरुतः स्तुवन्ति दिव्यैस्तवैः वेदैः शाङ्कपदक्रमोपनिषदैर्गायन्ति यं सामगाः। ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यं योगिनो यस्यान्तं न विदुः सुरासुरगणा देवाय तस्मै नमः। हे राम पुरुषोत्तम नरहरे नारायण केशव गोविन्द गरुडध्वज गुणनिधे दामोदर माधव। हे कृष्ण कमलापते यदुपते सीतापते श्रीपते वैकुण्ठाधिपते चराचरपते लक्ष्मीपते पाहि माम्। आदौ रामतपोवनादिगमनं। हत्वा मृगं काञ्चनं वैदेही हरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिर्दलनं समुद्रतरणं लङ्कापुरी दाहनं पश्चाद्रावणकुम्भकर्णहननम् एतद्धि रामायणम्। आदौ देवकी गर्भजननं गोपीगृहे वर्धनं मायापूतनजीवितापहरणं गोवर्धनोद्धारणं कंसोच्छेदनकौरवादिहननं कुन्तीसुतापालनम्। एतत् श्रीमद्भागवतपुराणकथितं श्रीकृष्णलीलामृतं। कस्तूरीतिलकं ललाटपटले वक्षःस्थले कौस्तुभं नासाग्रे वरमौक्तिकं करतले वेणुः करे कङ्कणं सर्वाङ्गे हरिचन्दनं सुललितं कण्ठे च मुक्तावलिः। गोपश्री परवेष्टितो विजयते गोपालचूडामणिः। फुल्लेन्दिवरकान्तिमिन्दुवदनं वरहावतंसप्रियं श्रीवत्साङ्गमुदारकौस्तुभधरं पीताम्बरं सुन्दरं गोपीनां नयनोत्पलार्चिततनुं गोगोपसङ्घावृतं गोविन्दं कणवेणुनादनपरं दिव्याङ्गभूषं भजे। सशङ्खचक्रं सकरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलकौस्तुभं श्रियं नमामि विष्णुं शिरसा चतुर्भुजम्। त्वमेव माता च पिता त्वमेव त्वमेव बन्धुः सखा त्वमेव त्वमेव विद्या द्रविणं त्वमेव त्वमेव सर्वं मम देव देव। राम रामेति रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने। श्री विष्णु विजय स्तोत्रम्। देवा ऊचुः नतास्म विष्णुं जगदादिभूतं सुरासुरेन्द्रं जगतां प्रपालकं यन्नाभिपद्मात् किल पद्मयोनिर्बभूव तं वै शरणं गता स्मः। नमो नमो मत्स्यवपुर्धराय नमोऽस्तु ते कच्छपरूपधारिणे नमः प्रकूर्मश्च नृसिंहरूपिणे तथा पुनर्वामनरूपिणे नमः। नमोऽस्तु ते शत्रुविनाशनाय रामाय रामाय दशास्यनाशिने प्रलम्बहन्त्रे सितवाससे नमो नमोऽस्तु बुद्धाय च दैत्यमोहिने म्लेच्छान्तकायापि च कल्किनाम्ने नमः पुनः क्रोडवपुर्धराय। जगद्धितार्थं च युगे युगे भवान् बिभर्ति रूपं त्वत्सुराभवाय निषूदितोऽयं ह्यधुना किल त्वया दैत्यो हिरण्याक्ष इति प्रगल्भः। यश्चेन्द्रमुखान् किल लोकपालान् संहेलया चैव तिरश्चकार स वै त्वया देवहितार्थमेव निपातितो देवधर प्रसीद। त्वमस्य विश्वस्य विसर्गकर्ता ब्राह्मेण रूपेण च देवदेव। पाता त्वमेवास्य युगे युगे च रूपाणि धत्से सुमनोहराणि। त्वमेव कालाग्निहरस्य भूत्वा विश्वं स्वयं नेष्यसि चान्तकाले। अतो भवानेव च विश्वकारण न ते परं जीवमजीवमीश। यत्किञ्च भूतं च भविष्यरूपं प्रवर्तमानं च तथैव रूपं सर्वं त्वमेवासि चराचराख्यं न भाति विश्वं त्वदृतेन किञ्चित् अस्तीति नास्तीति च भेदनिष्ठं। त्वय्येव भातं सदसत्स्वरूपं ततो भवन्तं कथमोऽपि देव न ज्ञातुर्महत्तव्यपक्वबुद्धिः ऋते भवत्पादपरायणं जनं तेनागता स्म शरणं शरण्यं। व्यास उवाच। ततो विष्णुः प्रसन्नात्मा उवाच त्रिदिवौकसः तुष्टोऽस्मि देवा भद्रं वो युष्मत्स्तोत्रेण साम्प्रतं य इदं पपठेद्भक्त्या विजयस्तोत्रमादरात् न तस्य दुर्लभं देवास्त्रिषु लोकेषु किञ्चन गवां शतसहस्रस्य सम्यग् दत्तस्य यत्फलं तत्फलं समवाप्नोति कीर्तनात् श्रवणान्नरः सर्वकामप्रदं नित्यं देवदेवस्य कीर्तनम् अतः परं महाज्ञानं न भूतं न भविष्यति। श्रीलक्ष्मीनारायणस्तोत्रम्। श्रीनिवास जगन्नाथ श्रीहरे भक्तवत्सल लक्ष्मीपते नमस्तुभ्यं त्राहि मां भवसागरात्। राधारमण गोविन्द भक्तकामप्रपूरक नारायण नमस्तुभ्यं त्राहि मां भवसागरात्। दामोदर महोदार सर्वापत्तिनिवारण हृषीकेश नमस्तुभ्यं त्राहि मां भवसागरात्। गरुडध्वज वैकुण्ठ निवासिन् केशवाच्युत जनार्दन नमस्तुभ्यं त्राहि मां भवसागरात्। शङ्खचक्रगदा पद्मधर श्रीवत्सलाञ्छन मेघश्याम नमस्तुभ्यं त्राहि मां भवसागरात्। त्वं माता त्वं पिता बन्धु सद्गुरुस्त्वं दयानिधिः त्वत्तोऽन्यो न परो देवस्त्राहि मां भवसागरात्। न जाने दानधर्मादि योगं यागं तपो जपं त्वं केवलं कुरु दयां त्राहि मां भवसागरात्। न मत्समो यद्यपि पापकर्ता न त्वत्समोऽथापि पापहर्ता विज्ञापितं त्वेतदशेषसाक्षिन् मामुद्धरार्थं पतितं तवाग्रे। श्रीनारायणस्तुतिः। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं। यं ब्रह्मा वरुणेन्द्ररुद्रमरुतः स्तुवन्ति दिव्यैस्तवैः वेदैः शाङ्कपदक्रमोपनिषदैर्गायन्ति यं सामगाः। ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यं योगिनो यस्यान्तं न विदुः सुरासुरगणा देवाय तस्मै नमः। हे राम पुरुषोत्तम नरहरे नारायण केशव गोविन्द गरुडध्वज गुणनिधे दामोदर माधव। हे कृष्ण कमलापते यदुपते सीतापते श्रीपते वैकुण्ठाधिपते चराचरपते लक्ष्मीपते पाहि माम्। आदौ रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेही हरणं जटायुमरणं सुग्रीवसम्भाषणं बाली निर्दलनं समुद्रतरणं लङ्कापुरी दाहनं पश्चाद्रावणकुम्भकर्णहननम् एतद्धि रामायणम्। आदौ देवकी गर्भजननं गोपीगृहे वर्धनं मायापूतनजीवितापहरणं गोवर्धनोद्धारणं कंसोच्छेदनकौरवादिहननं। कुन्तीसुतापालनम्। एतत् श्रीमद्भागवतपुराणकथितं श्रीकृष्णलीलामृतं। कस्तूरीतिलकं ललाटपटले वक्षःस्थले कौस्तुभं नासाग्रे वरमौक्तिकं करतले वेणुः करे कङ्कणं सर्वाङ्गे हरिचन्दनं सुललितं कण्ठे च मुक्तावलिः। गोपश्री परवेष्टितो विजयते गोपालचूडामणिः। फुल्लेन्दिवरकान्तिमिन्दुवदनं वरहावतंसप्रियं श्रीवत्साङ्गमुदारकौस्तुभधरं पीताम्बरं सुन्दरं गोपीनां नयनोत्पलार्चिततनुं गोगोपसङ्घावृतं गोविन्दं कणवेणुनादनपरं दिव्याङ्गभूषं भजे। सशङ्खचक्रं सकरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलकौस्तुभं श्रियं नमामि विष्णुं शिरसा चतुर्भुजम्। त्वमेव माता च पिता त्वमेव, त्वमेव बन्धुः सखा त्वमेव, त्वमेव विद्या द्रविणं त्वमेव, त्वमेव सर्वं मम देव देव। राम रामेति रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने। श्री विष्णु विजय स्तोत्रम्। देवा ऊचुः नतास्म विष्णुं जगदादिभूतं सुरासुरेन्द्रं जगदां प्रपालकं यन्नाभिपद्मात् किल पद्मयोनिर्बभूव तं वै शरणं गता स्मः। नमो नमो मत्स्यवपुर्धराय नमोऽस्तु ते कच्छपरूपधारिणे नमः प्रकूर्मस्य नृसिंहरूपिणे तथा पुनर्वामनरूपिणे नमः। नमोऽस्तु ते शत्रुविनाशनाय रामाय रामाय दशास्यनाशिने प्रलम्बहन्त्रे सितवाससे नमो नमोऽस्तु बुद्धाय च दैत्यमोहिने म्लेच्छान्तकायापि च कल्किनाम्ने नमः पुनः क्रोडवपुर्धराय। जगद्धितार्थं च युगे युगे भवान् बिभर्ति रूपं त्वत्सुराभवाय निषूदितोऽयं ह्यधुना किल त्वया दैत्यो हिरण्याक्ष इति प्रगल्भः। यश्चेन्द्रमुखान् किल लोकपालान् संहेलया चैव तिरश्चकार स वै त्वया देवहितार्थमेव निपातितो देवधर प्रसीद। त्वमस्य विश्वस्य विसर्गकर्ता ब्राह्मेण रूपेण च देवदेव पाता त्वमेवास्य युगे युगे च रूपाणि धत्से सुमनोहराणि। त्वमेव कालाग्निहरस्य भूत्वा विश्वं स्वयं नेष्यसि चान्तकाले अतो भवानेव च विश्वकारण न ते परं जीवमजीवमीश। यत्किञ्च भूतं च भविष्यरूपं प्रवर्तमानं च तथैव रूपं सर्वं त्वमेवासि चराचराख्यं न भाति विश्वं त्वदृते न किञ्चित् अस्तीति नास्तीति च भेदनिष्ठं त्वय्येव भातं सदसत्स्वरूपं ततो भवन्तं कथमोऽपि देव न ज्ञातुर्महत्तव्यपक्वबुद्धिः ऋते भवत्पादपरायणं जनं तेनागता स्म शरणं शरण्यं। व्यास उवाच ततो विष्णुः प्रसन्नात्मा उवाच त्रिदिवौकसः तुष्टोऽस्मि देवा भद्रं वो युष्मत्स्तोत्रेण साम्प्रतं य इदं पठेद्भक्त्या विजयस्तोत्रमादरात् न तस्य दुर्लभं देवास्। त्रिषु लोकेषु किञ्चन। गवां शतसहस्रस्य सम्यग् दत्तस्य यत्फलं तत्फलं समवाप्नोति कीर्तनात् श्रवणान्नरः। सर्वकामप्रदं नित्यं देवदेवस्य कीर्तनम्। अतः परं महाज्ञानं न भूतं न भविष्यति। श्रीलक्ष्मीनारायणस्तोत्रम्। श्रीनिवास जगन्नाथ श्रीहरे भक्तवत्सल लक्ष्मीपते नमस्तुभ्यं त्राहि मां भवसागरात्। राधारमण गोविन्द भक्तकामप्रपूरक नारायण नमस्तुभ्यं त्राहि मां भवसागरात्। दामोदर महोदार सर्वापत्तिनिवारण हृषीकेश नमस्तुभ्यं त्राहि मां भवसागरात्। गरुडध्वज वैकुण्ठ निवासिन् केशवाच्युत जनार्दन नमस्तुभ्यं त्राहि मां भवसागरात्। शङ्खचक्रगदा पद्मधर श्रीवत्सलाञ्छन मेघश्याम नमस्तुभ्यं त्राहि मां भवसागरात्। त्वं माता त्वं पिता बन्धु सद्गुरुस्त्वं दयानिधिः त्वत्तोऽन्यो न परो देवस्त्राहि मां भवसागरात्। न जाने दानधर्मादि योगं यागं तपो जपं त्वं केवलं कुरु दयां त्राहि मां भवसागरात्। न मत्समो यद्यपि पापकर्ता न त्वत्समोऽथापि पापहर्ता विज्ञापितं त्वेतदशेषसाक्षिन् मामुद्धरार्थं पतितं तवाग्रे। श्रीनारायणस्तुतिः। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं। यं ब्रह्मा वरुणेन्द्ररुद्रमरुतः स्तुवन्ति दिव्यैस्तवैः वेदैः शाङ्कपदक्रमोपनिषदैर्गायन्ति यं सामगाः। ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यं योगिनो यस्यान्तं न विदुः सुरासुरगणा देवाय तस्मै नमः। हे राम पुरुषोत्तम नरहरे नारायण केशव गोविन्द गरुडध्वज गुणनिधे दामोदर माधव। हे कृष्ण कमलापते यदुपते सीतापते श्रीपते वैकुण्ठाधिपते चराचरपते लक्ष्मीपते पाहि माम्। आदौ रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेही हरणं जटायुमरणं सुग्रीवसम्भाषणं बाली निर्दलनं समुद्रतरणं लङ्कापुरी दाहनं पश्चाद्रावणकुम्भकर्णहननम् एतद्धि रामायणम्। आदौ देवकी गर्भजननं गोपीगृहे वर्धनं मायापूतनजीवितापहरणं गोवर्धनोद्धारणं कंसोच्छेदनकौरवादिहननं कुन्तीसुतापालनम् एतत् श्रीमद्भागवतपुराणकथितं श्रीकृष्णलीलामृतं। कस्तूरीतिलकं ललाटपटले वक्षःस्थले कौस्तुभं नासाग्रे वरमौक्तिकं करतले वेणुः करे कङ्कणं सर्वाङ्गे हरिचन्दनं सुललितं कण्ठे च मुक्तावलिः। गोपश्री परवेष्टितो विजयते गोपालचूडामणिः। फुल्लेन्दिवरकान्तिमिन्दुवदनं। वरहावतंसप्रियं श्रीवत्साङ्गमुदारकौस्तुभधरं पीताम्बरं सुन्दरं गोपीनां नयनोत्पलार्चिततनुं गोगोपसङ्घावृतं गोविन्दं कळवेणुनादनपरं दिव्याङ्गभूषं भजे। सशङ्खचक्रं सकरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलकौस्तुभं श्रियं नमामि विष्णुं शिरसा चतुर्भुजम्। त्वमेव माता च पिता त्वमेव, त्वमेव बन्धुः सखा त्वमेव, त्वमेव विद्या द्रविणं त्वमेव, त्वमेव सर्वं मम देव देव। राम रामेति रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने। श्री विष्णु विजय स्तोत्रम्। देवा ऊचुः। नताः स्म विष्णुं जगदादिभूतं सुरासुरेन्द्रं जगदां प्रपालकं यन्नाभिपद्मात् किल पद्मयोनिर्बभूव तं वै शरणं गताः स्मः। नमो नमो मत्स्यवपुर्धराय नमोऽस्तु ते कच्छपरूपधारिणे नमः प्रकूर्मस्य नृसिंहरूपिणे तथा पुनर्वामनरूपिणे नमः। नमोऽस्तु ते शत्रुविनाशनाय रामाय रामाय दशास्यनाशिने प्रलम्बहन्त्रे सितवाससे नमो नमोऽस्तु बुधाय च दैत्यमोहिने म्लेच्छान्तकायापि च कल्किनाम्ने नमः पुनः क्रोडवपुर्धराय। जगद्धितार्थं च युगे युगे भवान् बिभर्ति रूपं त्वत्सुराभवाय निषूदितोऽयं ह्यधुना किल त्वया दैत्यो हिरण्याक्ष इति प्रगल्भः। यश्चेन्द्रमुखान् किल लोकपालान् संहेलया चैव तिरश्चकार स वै त्वया देवहितार्थमेव निपातितो देवधर प्रसीद। त्वमस्य विश्वस्य विसर्गकर्ता ब्राह्मेण रूपेण च देवदेव। पाता त्वमेवास्य युगे युगे च रूपाणि धत्से सुमनोहराणि। त्वमेव कालाग्निहरस्य भूत्वा विश्वं स्वयं नेष्यसि चान्तकाले। अतो भवानेव च विश्वकारण न ते परं जीवमजीवमीश। यत्किञ्च भूतं च भविष्यरूपं प्रवर्तमानं च तथैव रूपं सर्वं त्वमेवासि चराचराख्यं। न भाति विश्वं त्वदृतेन किञ्चित् अस्तीति नास्तीति च भेदनिष्ठं। त्वय्येव भातं सदसत्स्वरूपं ततो भवन्तं कथमोऽपि देव न ज्ञातुर्महत्तव्यपक्वबुद्धिः। ऋते भवत्पादपरायणं जनं तेनागताः स्म शरणं शरण्यं। व्यास उवाच। ततो विष्णुः प्रसन्नात्मा उवाच त्रिदिवौकसः। तुष्टोऽस्मि देवा भद्रं वो युष्मत्स्तोत्रेण साम्प्रतं। य इदं पठेद्भक्त्या विजयस्तोत्रमादरात् न तस्य दुर्लभं देवास्त्रिषु लोकेषु किञ्चन। गवां शतसहस्रस्य सम्यग् दत्तस्य यत्फलं तत्फलं समवाप्नोति कीर्तनात् श्रवणान्नरः। सर्वकामप्रदं नित्यं देवदेवस्य कीर्तनम्। अतः परं महाज्ञानं न भूतं न भविष्यति। श्रीलक्ष्मीनारायणस्तोत्रम्। श्रीनिवास जगन्नाथ श्रीहरे भक्तवत्सल लक्ष्मीपते नमस्तुभ्यं त्राहि मां भवसागरात्। राधारमण गोविन्द भक्तकामप्रपूरक। नारायण नमस्तुभ्यं त्राहि मां भवसागरात्। दामोदर महोदार सर्वापत्तिनिवारण हृषीकेश नमस्तुभ्यं त्राहि मां भवसागरात्। गरुडध्वज वैकुण्ठ निवासिन् केशवाच्युत जनार्दन नमस्तुभ्यं त्राहि मां भवसागरात्। शङ्खचक्रगदा पद्मधर श्रीवत्सलाञ्छन मेघश्याम नमस्तुभ्यं त्राहि मां भवसागरात्। त्वं माता त्वं पिता बन्धु सद्गुरुस्त्वं दयानिधिः त्वत्तोऽन्यो न परो देवस्त्राहि मां भवसागरात्। न जाने दानधर्मादि योगं यागं तपो जपं त्वं केवलं कुरु दयां त्राहि मां भवसागरात्। न मत्समो यद्यपि पापकर्ता न त्वत्समोऽथापि पापहर्ता विज्ञापितं त्वेदशेषसाक्षिन् मामुद्धरार्थं पतितं तवाग्रे।